चंद्रशेखर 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 पाही मंद्रशेखर चंद्रशेखर चंद्रशेखर राम रन सानुसरासन रजताद्रिशृंग केतनों सिंजनीकमच्युता नलसायक त्रिदिवालयेय रविवन्दितं चंद्रशेखरमाश्रये मम किं करिष्यति वययमः पंचपादपपुष्प गंधपदां भुजद्वयशोभितं पाललोचनजातपावकदद्दमन्मधवविग्रहं भस्मदिग्धकलेबर भवनासनों भवम्यय चंद्रशेखरमाश्रिए मम किंक्यति वै यम मतवारण मुख्यचर्म कृतरीय मनोहर पंकजासन पद्मलोचन चन्द्रशेखरमाश्रये मम किं करिष्यति वै भगाश हरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतचारुवामकले वरं श्वेळनीलगळं परस्वधारिणो मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं का समनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः भेषजं भवरोगिणामखिलापदामपहारिणम् चन्द्रशेखरमाश्रये मम करिष्यति वैयमः यमः भेषजम्भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हण चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिम् परात्परमप्रमेयमनुत्तमम् सोमवारुणभूहुतासन सोमपादिखिलाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनम् पुनरेव पालनतत्परं तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निस गणनाथयूधसमन्वितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः मृत्युभीतिमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पटे न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतमखिलार्धसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः